श्री गुरुभ्यो नमः हरि ओम। शुक्लाम्बरधरं विष्णुं शशिवर्णं दधुभुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये। ओम श्री परमात्मने नमः। अथ सप्तमोऽध्यायः ज्ञानविज्ञानयोगः। श्रीभगवान्वाचा मय्यासक्तमनः पार्था योगैर्युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा ज्ञासि तच्छृणु। ज्ञानन्तेऽहं सविज्ञानम् इदौ वक्त्याम्यशेषतः यज्ञात्वनेह भूयोऽन्यत् ज्ञातव्यमवशिष्यते। मनुष्याणां सहस्रेषु कच्चिद्यततिसिद्धये यतथामपि सिद्धानां कश्चिनां कश्चिना वेत्ति तत्त्वतः। भूमिरापानलो वायुः खं मनो बुद्धिरेव च अहंकार इति यं मे भिन्ना प्रकृतिरष्टदा। अपरेयमिस्तस्त्वान्यं प्रकृतिर्विद्धि मे परां जीवभूतां महाबाहो ययेदं धार्यते जगत्। एतद्योनीनि भूतानि सर्वाणीत्युपधारय अहं कृत्स्नस्य जगतः प्रभवः प्रलयस्तथा। मतः परतरं न्यान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इवाम्। रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दके पौरुषनृषु। पुण्यो गन्धः पृथिव्यां च तेजश्चास्मि विभावसौ। जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु। बीजं मां सर्वभूतानां विद्धि पार्था सनातनं। बुद्धिर्बुद्धिमतामस्मि तेजस्तेज्वस्विनामहं। बलं बलवतां चाहं कामरागविवर्जितं। धर्माविरुद्धभूतेषु कामोऽसि भरतर्षभ। ये चैव सात्विका भावाः राजसास्तामसाश्च ये मत्त एवेति तान् विद्धि न त्वहन्तेषु ते मयि। त्रिभिर्गुणमैर्भावैः येभिः सर्वमिदं जगत् मोहितन्नाभिजानाति मामेभ्यः परमव्ययम्। दैवीहेश गुणमयी ममामया दुरत्यया मामेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते। न मां दुष्कृतीनो मूढाः प्रपद्यन्ते नराधमाः। मया या प्रहृतज्ञानः आसुरं भावमाश्रिताः। चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुन। आर्थो जिज्ञासुरार्थार्थी ज्ञानी च भरतर्षभां। तेषां ज्ञानी नित्ययुक्तः एकभक्तिर्विशिष्यते। प्रियो हि ज्ञानिनोऽत्यर्थम् अहं स च मम प्रियाः। उदाराः सर्वये वैते ज्ञानीता ज्ञानित्वात्मैव मे मतम्। अस्तितः स हि युक्तात्मा मामेवानुत्तमं गतिम्। बहूनां जन्मनामन्ते ज्ञानवान् मान् प्रपद्यते। वासुदेवः सर्वमिति सहा महात्मा सदुर्लभाः। कामैस्तैर्सैर्हृतज्ञानाः प्रपद्यन्त्यन्यदेवताः। तन्तन्नियमास्ताय प्रकृत्या नियताः स्वया। यो यायै यान् तनुं भक्तः श्रद्धयार्चितुमिच्छति तस्य तस्याचलं श्रद्धां तामेव विविधाम्यहम्।
सतया श्रद्धया युक्ता तस्य आराधनमीहते लभते च तथा कामान् मय्येव विहितान् हितान् अन्तवत्तु फलं तेषं तद्भक्त्वत्वल्पमेधसां देवान् देवयजो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नम् मन्यन्ते माम बुद्धयः परं भावमजानन्तः मामव्यमनुत्तमम् नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो यन्नाभिजानाति लोको मामजमव्ययम् वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्याणि च भूतानि मान्तु वेद न कश्चन इच्छा द्वेष समुत्तेन द्वन्द्वमोहेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वो मोह निर्मुक्ताः भजन्ते मां दृढव्रताः जरा मरण मोक्षाय मामिश्रित्य यतन्ति ते ब्रह्म तद्वित्त कृत्स्नम् आध्यात्मन् कर्म चाखिलम् साधि भूतादि दैवं मां साधि यज्ञं च ये विदुः प्रयाणे काले पे चा मां हे विदुर्युक्त चेतसाः ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाय योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान विज्ञान योगो नाम सप्तमोऽध्यायः ओम श्री परमात्मने नमः अत अष्टमोऽध्यायः अक्षर ब्रह्म योगः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम आदिभूतं च किं प्रोक्तं आदिदैवं किमुच्यते आदियज्ञः कथं गोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं नेयोऽसि नियतात्मभिः श्री भगवान वाचम् अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूतभावोद्भवौ करः विसर्गकर्म संहितः आदिभूतं क्षरो भावः पुरुषाश्चादिदैवतम् आदियज्ञोऽहमेवात्रा देहे देहे भृतावरा अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरं यः प्रयाति समद्भावं याति नस्यत्र संशयः यय्यं वापि स्मरान् भावं त्यजत्यन्ते कलेवरं तन्तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु मामन्मस्मर युद्ध च मय्यर्पितमनो बुद्धिः मामेवैशस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविं पुराणमनुशासितारम् अनोरणीयां समानुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तपसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवुर्मध्ये प्राणमेवैष सम्यक् सतं परं पुरुषमुपैति विदिव्यम् यदक्षरौ वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यद्यच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सङ्ग्रहेण प्रवक्ष्ये
सर्वद्वाराणि संयम्य मनोहृदि निरुद्य च मूर्ध्वा जायात्मनः प्राणम् अस्तितो योगधारणम् अनन्यचेतसः सततम् यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालय मशाश्वतम् नाप्नुवन्ति महात्मानः संसिद्धिं परमं गताः अब्रह्मभुवनलोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तम् अहर्यद्ब्रह्मणो विदुः रात्रिंगीयुगसहस्रान्तम् देहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभावन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसन्निके भूतग्रामः स एवायम् भूत्वा भूत्वा प्रलीयते रात्र्यगमे वशः पार्थ प्रभवत्यहरागमे परस्परसस्मात्तु भावान्यो वक्तो वक्त्यात् व्यक्तात् सनातनः यस्स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोक्षर इत्युक्तम् इत्युक्तः तमाहू परमं गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभस्त्व त्वनन्यया यस्यान्तस्तानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिम् आवृत्तिं चैव योगिनः प्रयात याति तन्कालं रक्षामि भरतर्षभम् अग्निर्ज्योतिरः शुक्लः षण्मासा उत्तरायणम् तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमो रात्रिस्तथा कृष्णः षण्मासा दक्षिणायनम् तत्र चन्द्रमासं ज्योतिः योगी प्राप्य निवर्तते शुक्लकृष्णे गति हेते जगतः शाश्वते मते एकया यात्यनावृत्तिम् अन्याय वर्तते पुनः नैते स्मृतिपार्था जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदौ विदित्वा योगी परं स्थानमुपैति चाद्यम् ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायाय योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्म योगो नाम अष्टमोऽध्याय ओम श्री परमात्मने नमः अत नवमोऽध्यायः राजविद्य राजगुह्य योगः श्रीभगवान्वाचाम् इदं तु ते गुह्यतमं प्रवक्ष्यम्यन्यसूयवे ज्ञानविज्ञानसहितं यज्ञात्वमोक्षस्य शुभात् राजविद्या राजगुह्यं पवित्रमिदमुत्तमं प्रत्यक्षवागमनं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धादानः पुरुषः धर्मस्यास्य परन्तपाम् अप्राप्यमान् निवर्तन्ते मृत्युसंसारवर्त्मनि
मया तदमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहन्तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरं भूतभ्रन्न च भूतस्तः ममात्मा भूतभावनः यदाकाशोस्थितो नित्यं वायुः सर्वत्र गोर्वमहान् तथा सर्वाणि भूतानि मत्स्थानि च्युपधारय सर्वभूतानि कौन्तेय प्रकृतयैयान्ति मामिकं कल्पक्षये पुनस्तानि कल्पधौ विसृजाम्यहम् प्रकृतिं स्वामवृष्टभ्य विसृज्यामि पुनः पुनः भूतद्घ्राममिदं कृत्स्नम् अवश्यं प्रकृते वशात् न च मान्तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तन्तेषु कर्मसु मयाध्यक्षेण प्रकृतिः सूयते सचराचरम् हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढाः मानुषीं तनुमाश्रितं परं भावमजानन्तः मम भूतमहेश्वरम् मोघाशोमोघकर्मणः मोघज्ञानविचेतसः राक्षसीमासुरीं चैव प्रकृतिं मोहिनं श्रिताः महात्मानस्तु मां पार्थ दैवीं प्रकृतिमाश्रिताः भजन्त्यनन्यमनसः ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्त उपासते ज्ञानयज्ञेन चापन्ये यञ्जतो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं कर्तृरहंयज्ञः स्वदाहामहमौषधम् मन्त्रोऽहमेव मे वाज्यम् अहमग्निरहं हुतम् पिताहमस्य जगतः माता धाता पितामहः वेद्यं पवित्रमोङ्कारः रुक्सामयजुरेव च गतिर्भर्तप्रभुः साक्षी निवासः शरणं सुहृतं प्रभवः प्रलयस्थानं निधानं बीजमव्ययम् तपाम्यहमहं वर्षं निघृण्णं मृत्स्यजामि च अमृतं चैव मृत्युश्च सदश्चाहमर्जुन त्रैविद्यमां सोमपाहूतपापः यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति दिव्यान् दिवि देवभोगान् ते तं भुक्त्वा सर्वलोकौ विशालं क्षीणे पुण्यमर्त्युलोकौ विशन्ति एवं त्रयी धर्ममनुप्रपन्नाः गतागतं कामकामलभन्ते अनन्याश्चिन्तयन्तो मां ये जनः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमौ वहाम्यहम् एपन्यदेवता भक्तः यजन्ते श्रद्धयान्विताः तेऽपि मामेव कौन्तेय यजन्त्यविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु मामभिजानन्ति
तत्वेनातश्चवन्तिते यान्ति देवव्रता देवान् पितॄन्यान्ति पितृव्रताः भूतानि यान्ति भूतेज्ञः भूतेज्यः यान्ति मध्याजिनोऽपि माम् पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयुच्छति तदहं भक्त्युपप्रहृतां अश्नामि प्रयतात्मनः यत्करोषि यदश्नासि यज्जुहोषि ददासि यत्तपस्यसि कौन्तेय तत्कुरुष्व पदमदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयोगयुक्तात्मा विमुक्तो मामुपैप्स्यसि समोऽहं सर्वभूतेषु न मे द्वेष्योऽस्ति न प्रियाः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदाचारः भजते मामन्यभाक् साधुरेव स मन्तव्या सम्यग्वा व्ययोवसितो हि सः क्षिप्रं भवति धर्मात्म्या तत्त्वच्चान्तिनं निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थव्यपाश्रित्या येऽपि सुः पापयोनयः स्त्रियो वैश्यस्तथा शूद्राः तेऽपि यान्ति परां गतिम् किं पुनर्ब्राह्मणः पुण्याः भक्ता राजर्षयस्तथा अनित्यमसु कल्लोकम् इमं प्राप्य भजस्व माम् मन्मनाभावमद्भक्तः मध्याजी मां नमस्कुरु मामे वैश्यसि यक्तेवम् आत्मानं मत्परायणः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे राजर्गुह्ययोगो नाम नवमोऽध्यायः ॐ श्रीपरमात्मने नमः अथ दशमोऽध्यायः विभूतियोगः श्रीभगवान्वाचा भूय एव महाबाहो शृणु मे परमवचः यत्तेऽहं प्रियमाणाय वक्ष्यामि हितकाम्यया न मे विदुःसुरागणाः प्रभवन्न महर्षयाः अहमादिर् हि देवानां महर्षीणां च महर्षीणां च सर्वशः यो मामाजमानादिञ्च वेत्ति लोकमहेश्वरम् असम्मूढः सामत्मर्त्येषु सर्वपापैः प्रमुच्यते बुद्धिर्ज्ञानमसम्मोहः क्षमा सत्यन्तमश्रमाः सुखं दुःखं भवो भावः भयं चापभयमेव च अहिंसा समता तुष्टिः तपोदानै यशो यशः भवन्ति भावभूतानां मत्त एवा पृथग् विधाः महर्षयः सप्तपूर्वे चत्वारो मनवस्तता मद्भावा मानसा जातः एषा लोक इमः प्रजाः एता विभूतियै योगं च मम यो वेत्ति तत्त्वतः स्वविकम्पेन योगेन युज्यते नात्र संशयः अहं सर्वस्य प्रभुवः मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विताः मच्चित्ता मद्गतप्राणः
बोधयन्तः परस्परं कथयन्तश्च मां नित्यं तुष्यन्ति च मरमन्ति च तेषां सततयुक्तानां भजतं प्रीतिपूर्वकं ददामि बुद्धियोगन्तं येन मामुपयान्ति ते तेषामेवानुकम्पार्था अहं मग्नानजन्तमहा नाशयाम्यात्मभावस्तः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यं अधिदेवमजौ विभुम् अहुस्त्वां मृषयाः सर्वे देवशिर्नारदस्तता असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतद्धृतं मन्ये यन्मानो वदसि केशवाम् नहि ते भगवन् व्यक्तिं विदुर्देवान दानवाः स्वयमेवात्मनात्मानं वेत्तत्वं पुरुषोत्तम भूतभावान भूतेश देवदेवा जगत्पते वक्तुमर्हस्य शेषेण दिव्याह्यात्मविभूतया याभिर्विभूतिर्लोकान् इमां स्वव्यापतिष्ठत्सि। कतौ विद्यमहै योगिन् त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवान् मया विस्तराणेत्मनो योगं विभूतिं च जनार्दना भूयः कथया तृप्तिर्हि शृण्वतो नास्ति मे मृतम्। श्रीभगवान्वाचां हन्त ते कथयिष्यामि दिव्यात्मविभूतया प्राधान्यतः कुरुक्षेष्टाम् नास्यन्तो विस्तरस्य मे अहमात्मा गुणाकेशा सर्वभूताशयस्थितः अहमादिश्च मध्यञ्च भूतनामन्त एव च आदित्यनामहं विष्णुः ज्योतिषां रविरंशुमान् मरीचिर्मारुतामस्मि नक्षत्राणामहं शशी वेदानां सामवेदोऽस्मि देवनामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतनामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेशो यक्षरक्षसां वसूनां पावकाश्चास्मि मेरुशिशिरिणामहम् पुरोदसां च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानीनमहं स्कन्दः सरसामस्मि सागरः महर्षीणां भृगुरहं गिरिमस्मैकमक्षरं यज्ञानां जपयज्ञोऽस्मि सावराणां हिमालयः अश्वतः सर्ववृक्षाणां देवर्षीणां च नारदाः गन्धर्वाणां चित्ररथः सिद्धानां कपिलो मुनिः उच्चैश्रवसमाश्वानं विद्धि मामामृतोद्भवम् ऐरावतं गजेन्द्रेणां नराणां च नराधिपम् आयुधानमहौ वज्रं देहुनामस्मि कामधुक् प्रजन्नाश्चास्मि कन्दर्पाः सर्पणामस्मि वासुकिः अनन्ताश्चास्मि नागानं वरुणो यादसामहं पितॄणामयामा चास्मि पितॄणामयमर्यमा चास्मि यमः संयातमहमम्।
संयातमतामहम्। प्रह्लादाश्चास्मि दैत्यानां कालकलयतामहं मृगाणां च मृगेन्द्रो अं वैनतेयश्च पक्षिणां पवनः पवितापवतामस्मि रामशस्त्रभृतामहं जुषूणां मकरश्चास्मि स्तोत्रसामस्मि जाह्नवीं सर्गनामादिरान्तश्च मध्यं चैवाहम् अर्जुन अध्यात्मविद्यविद्यानां वादः प्रवदतामहम् अक्षराणामकरोऽस्मि द्वन्द्वः समासिकस्य च अहमेवाक्षयः कालः दाताहं विश्वतोमुखः। मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिश्रीवार्क्षनारीणां स्मृतिर्मेधातृतिक्षमा बृहत्सामतासाम्नं गायत्री छन्दसामहं मासानां मार्गशीर्षो अमृतोन् मासानां मार्गशीरोऽहं ऋतूनां कुसुमाकरः द्यूतं चलयतामस्मि तेजस्तेज्वस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सत्त्वं सत्त्वमवतामहम्। वृष्णीनाव्ये वासुदेवोऽस्मि पाण्डवान् धनञ्जयः मुनीनामप्यहो व्यासः कवीनामुशना कविः दण्डो दमयतामस्मि नीतिरस्मि जिगीषितां मौनं चैवास्मि गुह्यानां राणं ज्ञानवतामहम्। यच्छापि सर्वभूतानां बीजं तदमहर्जुन न तदस्ति विना यत्स्यात् तन्मया भूतं चराचरम्। नान्तोऽस्ति मम दिव्यानां विभूतीनां परन्तपा एषा तु द्वेषतः प्रोक्ता विभूतिर्विस्तरो मया यद्याद्विभूतिमत्तत्त्वं श्रीमधुर्जीतमेव च तत्ते देवमगच्छत्वं मम तेजोषसंभवम्। अथवा बहुनैतेन किञ्ज्ञाने ज्ञातेन तवार्जुना विष्टबाह्यामिदं कृत्स्नम् एकांशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाय योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ एकादशोऽध्यायः विश्वरूपदर्शनयोगः। अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसंज्ञितं यत्त्वा योक्तौ वचस्तेन मोहोऽयौ विगतो मम भवाप्ययौ हि भूतानां श्रुतौ विस्तरशो मया तत्त्वकमलपत्राक्षा महात्म्यामपि चाव्ययम्। एवमेताध्यतार्थं त्वम् आत्मानं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम। मन्यसे यदि तच्छक्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम्। श्रीभगवान्वाचं पश्य मे पार्थरूपाणि शशशोथ सहस्रशः
नानाविधानि दिव्यानि नानावर्णकृतीनि च पश्यादित्यान् स्ववसून् रुद्रान् अश्विनो मरुतस्तता बहून्या दृष्टपूर्वाणि पश्याश्चर्याणि भारत इहैकस्तं जगत्कृत्स्नं पश्याद्या सचारचं सचराचरं मम देहे गुडाकेशा यच्छान्यद्द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अनेनैव स्वचक्षुषा दिव्यं ददामि ते चक्षुः पश्य मे योगमैश्वरम् सञ्जय उवाच एवमुक्त्वा ततो राजन् महायोगेश्वरो हरिः दर्शयामास पार्थाय परं रूपमैश्वरम् अनेकवक्त्रनयनम् अनेकद्भुतदर्शनम् अनेकदिव्यभरणं दिव्यानेकोद्युतायुधम् दिव्यमाल्याम्बरधरं दिव्यगन्धानुलेपनम् सर्वश्चर्यमयं देवम् अनन्तं विश्वतोमुखम् दिवि सूर्यसहस्रस्य भवेद्युगपदुत्थितां यदि भाससदृशी सा स्यात् भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृत्स्नं प्रविभक्तमनेकदाम् अपश्यद्देवदेवस्य शरीरे पाण्डवस्तदा ततः स विस्मयाविष्टः हृष्टरोमादनञ्जयाः प्रणम्या शिरसा देवं कृताञ्जलिरिभाषताम् अर्जुन उवाच पश्यामि देवांस्तव देवदेहे सर्वांस्तथा भूतविशेषसङ्गान् ब्रह्माणमीशं कमलासनस्थं ऋषीं च सर्वानुरगांश्च दिव्यान् अनेकबाहूदरवक्त्रनेत्रं पश्यामि त्वां सर्वतोऽनन्तरूपम् नातन्नमध्यन्नपुनस्तवादिं पश्यामि विश्वेश्वर विश्वरूपा किरीटिनं गदिनं चक्रणिं च तेजोराशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निरीक्षं समन्तात् दीप्तानलार्कद्युतिमप्रमेयम् त्वमक्षरं परमौ वेदितव्यं तमस्य विश्वस्य परन्निधानं तमव्ययः शाश्वतधर्मगोप्ता सनातनस्त्वं पुरुषो मतो मे अनादिमध्यान्तम् अनन्तवीर्यम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वां दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदन्तपन्तम् द्यावा पृथिव्योरिदमन्तरं हि व्याप्तं त्वयक्येन दिशश्च सर्वाः दृष्टाद्भुतं रूपमुग्रन्तवेदम् लोकत्रयं प्रव्यतितं महात्मम् अमीहि त्वां सुरसङ्गविशन्ति केचिद्भिधाः प्राञ्जलयो गृह्णन्ति स्वस्तित्युक्त्वा महर्षिसिद्धसङ्गाः स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः रुद्रादित्यवसुवो ये च साध्यः विश्वेश्विनो मरुतश्चोष्मपाश्च
गंधर्व यक्षासुर सिद्ध संगा वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रूपं महत्ते बहुवक्त्र नेत्रं महाबाहो बहुबाहुर्पादं बहूदरं बहुधंस्राकरालं दृष्ट्वा लोकः प्रव्यतिर् व्यतितास्तवाहम्। नभस्पृशं दीप्तमनेकवर्णं व्यातानां दीप्तविशालनेत्रं दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा धृतिं न विन्दामि शमं च विष्णो। दंष्ट्राकरलकरालानि च ते मुखानि दृष्टैव कालानलसन्निभानि दिशो न जाने न लभे च शर्मा प्रसीद देवेश जगन्निवासा। अमी च त्वां धृतराष्ट्रस्य पुत्राः सर्वे सहैव मणिपालसङ्गैः भीष्मो द्रोणसूतपुत्रस्ततासौ सहस्मादियरैपियोदमुकैः वक्त्राणि ते त्वरमाणविशन्ति दंष्ट्राकरालानि भयानकानि केचिद्वलग्नादशनान्तरेषु सन्दृश्यन्ते चूर्णितैः रुत्तमाङ्गैः। यथा नदीनां यथा नदीनां बहवो भुवेगाः समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरालोकवीरा विशन्ति वक्त्राण्यभिज्वलन्ति। यथा प्रदीप्तं ज्वलन् पतङ्गाः विशन्ति नाशाय संवृद्धवेगाः तथैव नाशाय विशन्ति लोकाः तवापि वक्त्राणि संवृद्धवेगाः। लेलीह शीघ्रसमानः समन्तात् लोकान् समग्रान् वदनैर्ज्वलद्भिः तेजोभिरापूर्य जगत्समग्रम् भासस्तवोग्राः प्रसपन्ति विष्णो। अक्याहिमेको भवानुग्ररूपः नमोऽस्तु ते देववरा प्रसीद विज्ञातुमिच्छामि भवन्तमाद्यं नहि प्रजानामि तव प्रवृत्तिम्। श्रीभगवान्वाच कालोऽस्मि लोकक्षयकृत्प्रवृद्धः लोकान् समाहर्तुमिह प्रवृत्तः रुथेऽपि त्वां भविष्यन्ति सर्वे ये वस्तिता प्रत्यनिकेषु योधाः। तस्मात् त्वमुत्तिष्ठ यशो लभस्व जित्वा शत्रून् भुक्त्वा राज्यं संवृद्धं मय्यैवैते निहताः पूर्वमेव निमित्तमात्रं भव सव्यसाचिम्। द्रोणं च भीष्मं च जयद्रथं च कर्णं तथान्यान्यपि योधवीरान् मया हतांस्त्वां जहिमावृत्प्यतिष्ठाः युध्यस्वजेतासि रणे सपत्तान्। सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य सञ्जय उवाच एतच्छ्रुत्वा वचनं केशवस्य कृताञ्जालिर्वेपमानकिरीटी नमस्कृत्वा भूय वेवाह कृष्णं सगद्गदं भीतभीतः प्रणम्य। अर्जुन उवाच स्थाने हृषिकेश तव प्रकीर्त्य जगत्प्रहृष्य तन्त्यनुरुज्यते च
रक्षांसि भीतानि दिशो द्रवन्ति सर्वे नमस्यन्ति च सिद्धसङ्गाः। कस्माच्छते नानमरेन्महात्मान् गरीयसे ब्रह्मणोऽप्यादिर्कर्त्रे अनन्तदेवेश जगन्निवासा त्वमक्षरं सदसत् परं यैयत्। त्वमादिदेवः पुरुषः पुराणः त्वमस्य विश्वस्य परन्निदानं वेत्तासि वेदं च परं च धामा त्वया ततौ विश्वमनन्तरूपा। वायुर्यमोऽग्निर्वरुणश्शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेऽस्तु सहस्र कृत्वा पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्ताद्धता पुष्यतस्ते नमोऽस्तु ते सर्वत एव सर्वा। अनन्तवीर्यमितविक्रमस्त्वं सर्वं समाप्नोषि ततोऽसि सर्वाः। सखेति मत्वा प्रसभै यदुक्तं हे कृष्ण हे यादव हे सकेति अजानता महिमानन्तवेदम् मया प्रमाद प्रणयेन वापि यच्चावहा सार्थ मसत्कृशोऽसि। विहारशय्यसनभोजनेषु एको तव पच्युत तत्समक्षं तत्क्षमयात्वा महमप्रमेयम्। पितासि लोकस्य चराचरस्य त्वमस्य पूजश्च गुरुर्गरीयान् नत्सत्स्वमोऽस्तैस्तद्भ्यधिक्कः कुतोऽन्य सॉरी सॉरी पितासि लोकस्य चराचरस्य तमस्य पूजश्च गुरुर्गरीयान् नत्वत्समोऽस्तैस्तैर्भयधिक कुतोऽन्यः। लोकत्रये प्रप्य प्रतिप प्रभावा प्रतिम प्रभाव तस्मात् प्रणम्य प्रणिधाय कायं प्रसादये त्वामहमीश मीड्यं। पितेव पुत्रस्य सखेव सुख्यो प्रियः प्रियार्हसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा भयेन च प्रविदितं मनो मे तदेव मे दर्शय देवरूपं प्रसीद देवेश जगन्निवास। किरीटनं गदिनं चक्रहस्तम् इच्छामि त्वां द्रष्टुमहं तथैव तेनैव रूपेण चतुर्भुजेन सहस्रबाहो भव विश्वमूर्ते। श्रीभगवान्वाचां मया प्रसन्नेन तवार्जुनेदं रूपं परं दर्शिमात्मयोगात् तेजोमयं विश्वमनन्दमाद्यं यन्मे त्वद्वयेन न दृष्टपूर्वम्। न वेदयज्ञाद्यन्यनैर्न ध्यानैः न चाक्रियाभिर्न तपो विरुग्रैः एवं रूपशक्य अनृन लोके द्रष्टुं त्वद्वेन कुरु प्रवीरा। मा ते व्यतामा च विमूढभावः दृष्टारूपन् घोरमिदुग्नेमेदम्। व्यपेतभिः प्रीतिमनाः पुनस्त्वं तदेव मे रूपमिदं प्रपश्य। सञ्जय उवाच इत्यर्जुन वासुदेवस्ततोक्त्वा स्वकं रूपं दर्शयामास भूयः। अश्वासयामास च भीतमेनं भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच दृष्ट्वेदं मानुषं रूपं
तव सौम्यं जनार्दन इदानीमस्मि संवृत्तः सचेतः प्रकृतिं गतः। श्रीभगवान्वाच सुदुर्दर्शमिदं रूपं दृष्टवानसि यन्मम देवाप्यस्य रूपस्य नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसान न दानेन न तेज्यचेज्यया शक्या एवं विदो द्रष्टुं दृष्टवानसि मायता। भक्त्या त्वनन्यया शक्यः अहमेव विदोऽर्जुन ज्ञातुं द्रष्टुं च तत्त्वेन प्रवेष्टं च परन्तपाम्। मत्कर्मकृन्मत्परमः मद्भक्तसङ्गवर्जितः निर्वैरः सर्वभूतेषु यः स मामेति पाण्डवाम्। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोगो नाम एकोदशोऽध्यायः। ॐ श्रीपरमात्मने नमः। अथ द्वादशोऽध्यायः भक्तियोगः। अर्जुन उवाच एवं सततयुक्ता ये भक्ता स्वां पर्युपासते ये चाप्यक्षरमाव्यक्तं तेषां के योगवित्तमाः। श्रीभगवान्वाच मय्यावेश्यमनो ये मां नित्ययुक्त उपासते श्रद्धया परयोपेताः ते मे युक्ततमामताः। ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवं सन्नियेमिन्द्रियाग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः। क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखं देहवद्भिर्व्याप्यते। ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मान्द्यायन्त उपासते। तेषामहं समुद्धार्था मृत्युसंसारसागरात् भवामि न चिरात् पार्था मय्यवेशितचेतसां मय्येव मन आधत्स्वा मयि बुद्धिन्निवेशया निवसष्यसि मय्येव अथ ऊर्ध्वन्न संशयः। अत्तचित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः ममापि चुप्तं धनञ्जयम् अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भवाम् मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अथैतद्योपशक्तोऽसि कर्तुम् मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानन्तु विशिष्यते सॉरी श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानौ विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम्। अद्वेष्टा सर्वभूतानां मैत्रकरुण एव च निर्ममो निरहंकारा समदुःखसुखक्षमी सन्तुष्टः सततयोगी यतात्मा दृढनिश्चयः। मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियाः। यस्मान्नो द्विजते लोकः
लोकान्न द्विजते जयः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियाः अनिपेक्षशुचिर्दक्षः उदासीनो गतव्यताः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समःसङ्गविवर्जितः तुल्यानिन्दस्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धाधानपत्मत्परमः भक्तास्तेऽतीव ते मे प्रियाः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायै योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगो नाम द्वादशोऽध्यायः।